अधिपतिं हवामहे विभिनन्दनिधिपतिं हवामहे वसोममाहवयामि गर्भं मात्रयाशीर्वदं गणपत्याद्यत्राभिर्देवताभ्यो नमः सङ्गपङ्गाय सपरिवाराय ऊतवैवचमृतनैवेद्यं स्वाहा। नैवेद्यं द्रवतैः आचमनीयकं स्वधा प्राणादि पञ्चमुद्रा प्रदर्श्य पुनः आचमनीयकं स्वधा मुखवासं नमः। मुखवासं ते आचमनीयकं स्वधा। मन्त्रपुष्पाञ्जलि गृहीत्वा रसायने वसति वै कण्ठे तो विष्णुः सदा ब्रह्मादौ जठरे च भूतनिवहा क्षितश्च दिग्पालका सप्तद्वीप समुद्रमातृधरणी ग्रामेश्वरी संस्थिता विघ्नेश गणेश तथो द्विजठर सचिन्त्यता पूजयेत्। वरार्चित देवताभ्यो नमो नमः। ध्याय ध्यान पुष्पाञ्जलि समर्पयामि। नमस्करोमि नमो नमः। नमस्कार। पूर्णासा पूर्णसङ्कासा पूर्णचैव मनोरथा पूर्णकुम्भ प्रसादेन कर्म मे पूर्णतां व्रजे। नमो गणेश विघ्नेश गिरिजा नन्दन प्रभो मम विघ्न निहन्त्यास सर्वसिद्धि प्रदो भव। पदार्चित देवताभ्यो नमो नमः। ततः संकल्प।